सिद्धं पङ्के कृतमपूज्यया शङ्करीयस्य रामाय शङ्कराचार्यमाश्रये प्रह्लादवरदो देवो यो नृसिंहः परो हरिः नृसिंहोपासकं नित्यं तं नृसिंहं भजे श्री सच्चिदानन्द शिवानन्दसिंहभारतीन्द्रान् विद्यानिधिं मन्त्रनिधिं सदात्मनिष्ठान् भजे मानवशम्भुरूपान् सदात्मज्ञाननिरतं विषयेभ्यः पराङ्मुखम् नौमि शास्त्रेषु निष्णातं चन्द्रशेखरभारतीं विवेकिनं महाप्रज्ञं गौर्योदार्यक्षमानिधिं सदाभिनवपूर्वं तं विद्यातीर्थगुरुं भजे अज्ञानाञ्जाह्नवीतीर्थं विद्यातीर्थं विवेकिनां सर्वेषां सुखदं तीर्थं भारतीतीर्थमाश्रये विद्याविनयसम्पन्नं वीतरागं विवेकिनं वन्दे वेदान्त